शिवपदमणिमाला। शिवेति द्वौ वर्णौ वरपदनयध्वंसगरुतौ तटौ संसाराब्धेर्निजविषय बोधाङ्कुरदले श्रुतेरन्तर्गोपायित पररहस्यौ हृदि चरौ घरट्टग्रावाणौ भवविटपि बीजौघदलने। शिवेति द्वौ वर्णौ जननविजयस्तम्भकलसौ दुरं तां तद्ध्वान्त प्रमथन शुभाधानचतुरौ महायात्राध्वन्य प्रमुखजनता कञ्चुकिवरौ मरुज्झम्पायौतौ कृतफल नवाम्भोदमधने। शिवेति द्वौ वर्णौ शिवमवदतां चैव वसुधामुभाभ्यां वर्णाभ्यां रथरधिकयो राज्यकलनात् ततः सर्वशेषः परिकर इहात्यत्किमपि नो क्व चाहं कृत्वं वा क्व वरमिदमूह्यं बुधगणैः। शिवेति द्वौ वर्णौ इह पर सुखाधानचतुरौ क्रमोच्चाराद्धातोर्विनिमयवशादर्थघटने रहस्यार्थो ह्येषः प्रकटयति नाम्नि क्षितिरथं प्रजानामानन्दं किमिति न विदुर्मूढधिषणाः। शिवेति द्वौ वर्णौ यजुषि तु चतुर्ध्येकवचनो नमः पूर्वो मन्त्रः समजनि जनिध्वंसहतये। तथापि प्रज्ञान्धाः जननमृतिनक्राहि जटिले पतन्त्येतच्चित्रं भवजलधिपङ्के शिव शिव। शिवेति द्वौ वर्णौ भजत भजदानन्दजनके भुवो भर्ता भूत्वा स तु भवति मुक्तेरपि तथा। उभाभ्यां वर्णाभ्यामधिगमयतार्थं विनिमयात् ववर्णो भूभारं दिशति हि शिकारः परपदम्। शिवेति द्वौ वर्णौ द्विवचनकृतद्वन्द्वकलनाद् भ्रुवन्तौ गूढार्थं भगवदनुबन्धान् वितधियः न कश्चिन्मन्त्रश्च प्रथयति तदर्थानुगमनं ततोऽयं सर्वासु श्रुतिषु जयघण्टा विजयते। शिवेति द्वौ वर्णौ प्रथममभिधायानुगुणतः अधो मे सन्धानाद्गतिरिति च सन्धाय पठतः न कालो बध्नाति त्यजति ननु तत्काल इह वः किमर्थं संसारे पतथ यतथेमं मनुवरं। शिवेति द्वौ वर्णौ चरमपदविश्वस्वरयुता वहं शब्दोच्चारात् भवति खलु वर्णत्रयमनुः। इमं प्राणायामैः पठथ हठयोगादिभिरलं भवेदात्मे सैक्यं करबदरतुल्यं बुधवराः। शिवेति द्वौ वर्णौ मम कनकरत्नायुषकथा सुधा भोगा भोगा मनुजप तपोध्यानविधयः प्रथा बोधस्मृतिरतिगतिप्राप्तिनिधयः भवेतां प्रारब्ध प्रमथनशुभाधानचतुरौ। शिवेति द्वौ वर्णौ प्रतिनरधरौ मुक्तिजनने जनुर्लक्षाकोटि प्रमथनपरावित्यसदृशौ कियन्तो विस्रस्ता जगति जनका मज्जननतः स्मृतिं यज्ञे चित्तं शिव शिव कदाप्यस्तु न जनुः। शिवेति द्वौ वर्णौ इह जनुषि लब्धौ किल मुया पुरा गङ्गा स्नाता ननु किमु कृतं चाध्वरशतं जडस्यैवं किं स्याज्जनककृतमाद्यं खलु तपः कुमारो मे स्यादित्यनुमितमिदं तद्धि परमं। शिवेति द्वौ वर्णौ शिव शिव कदा नो पठितवान् पुरा नो चेत् किं स्वित् जठरपिठरी संस्थितिरियं क्व शम्भोर्नामोक्तिः क्व जनन कथा चण्डकिरणे। तपत्यभ्रेदभ्रमणमिह किं स्याद्धि तमसः। शिवेति द्वौ वर्णौ निरतदुरितध्वंसनपरौ अयत्नाद्यस्यास्तां जगति सकृदास्यां तरगतौ न तस्याप्यासास्य सुरकुलधुरीणस्य निलयः न धातुस्तस्यासीत् पितुरपि स सर्वस्य जनकः। शिवेति द्वौ वर्णौ जगपति समवायस्तदपरं निमित्तं वर्णानां श्रुतिपथरहस्यं निगदितं न चेदित्थं सृष्टौ परिकर इहान्योऽस्ति यदि कः। शिवे सर्वाद्वैते न किमपि च वस्तु प्रथयति। शिवेति द्वौ वर्णौ वचसि मनसि ध्वस्तदुरितौ प्रहृत्यान्तर्ध्वान्तं मिहिरशशिनो शक्तिमघनां प्रहस्य व्याख्यातस्तदुचित तमोभेदनपदे समासेनो षष्ठी विकसति तृतीयैव सुकरा। शिवेति द्वौ वर्णौ भुवनभवजाताण्डघटना पटिष्ठे चोद्वाधस्फुटपटुतरे खर्परयुगे शिवो लिङ्गं सर्वं तदुदरगतं स्याद्धि निगमः तथा वादी सत्यं वदति खलु तत्केन भवति। शिवेति द्वौ वर्णौ भजयज शिवार्धाङ्गवपुषं त्यजा सन्तं मार्गं व्रज शिवपुरीं मुक्तिनिलयां न चेदेतौ वर्णौ भजसि यज दैवास्य ममुतः त्यज स्रौतं मार्गं व्रज निरयमिच्छैव सुखदा। शिवेति द्वौ वर्णौ पठति स महान् धातृविषये पलायध्वं यूयं भवथ भयभीता यमभटाः पतन्त्या संसारभ्रमणपरिताप प्रमथन प्रचण्डास्तस्याग्रे प्रमथपतिवीक्षारसझराः। शिवेति द्वौ वर्णौ मम विमलजन्मावनिरुहः फले द्वे तत्रैकं जनयति रुचिः पायसमयीः फलत्येकं सर्पिद्वयमपि मदग्रग्रसनतः त्वरत्येकास्वादे नमति रुचितासीद्विकलने।